महालक्ष्मी नमः ओम श्री गुरुभ्यो नमः हरि को स्थापता स्था यज्ञधर्मस्य सर्वधर्मस्वरूपिनि अवतार वरिष्ठाया राम कृष्णाये नमः पवित्रं च वित्तं पवित्रं जीवनं कदा पवित्रतास्वरूपिण्यै तस्यै नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित् सुखस्वरूपाय स्वामी गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्मा तस्मै श्रीगुरवे शान्ताय ना कारणत्रयहेतवे निवेदयामि चात्मानं गतिस्त्वं परमेश्वर सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते। ते वसुदेवसुतं देवङ्गं स देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा